नारायणा भगवन्नमस्ते गुरो भगवन्नमस्ते नाल्पत्ति दशकम् नाल्पतिरेण्ड् शगडासुरवदम् कदाभिजन्मर्चदिने तव प्रभो निमन्त्रिताजादिवधूमहीसुराः महानसस्त्वाम् सविदेताय महानसादौ ववृते व्रजेश्वरी ततो भवत्राण नियुक्तबालक प्रपीति सङ्क्रन्दन सङ्कुलारवैः विमिश्रमस्रावि भवत्समीपदघ तदस्तदा कर्णनसम्भ्रमशम प्रकम्बिवक्षो जभरा व्रचाङ्गनाः भवमन्दर्दृशः समन्ददघ विनिष्पतद्दारुणधारुमद्यघम् शिशोरहो किम् किमबूदि द्रुधम् प्रदाव्यनन्दः पशुपाच भवन्दमालोक्य यशोदयादृधम् శమాసన్ అశ్రుజలాద్రలోచనా కస్కౌను విస్మయో కౌదస్కు విస్మయ విషంగడమ్ విపాడీదం నారణం కిచిదిహేది స్దా స్వనాసికా దత్తకరాస్వదీక్షమకస్ पयोदरार्तिनः प्ररोदने लोलपदाम्बुजाहदम् मया मया दृष्ट मनो विपर्यगाद् इतीशते पालकबालका जगुः बिया तदा किञ्चिदचानतामिदम् कुमारकाणाम् अतिदुर्गडम् वचक भवत्प्रभावा मना कि वा शङ्ग्यददृष्टपूदनैः प्रवालताम्रम् किमिदम् पदम् छदम् सरोजरोम्योनुखरौ विरोचितौ प्रसर्पत् करुणातरङ्गिताः त्वदङ्गमापस्तु शुरङ्गना जनाः अये सुदं देहि जगल्पदेहे, कृपातरङ्गपाताद् परिपादमध्यमे इति स्म सङ्गृह्य पितादङ्गहम् मुगुर्मुगुः अनो निलीन, किल हुमागद सुरारिरेवम् भवता विहिंसितकः रजोऽनो दृष्टम् ममुच्य तत्कदम् सशुद्धसत्त्वे त्वयिलीनवान् ध्रुवम् प्रपूजितैः तत्र तदो द्विजादिभिः विशेषदो लम्बितमङ्गलासिषक निचैर्बाल्य रसैर्विमोहयन् मरुत्पुराधीश रुजाम् जगिहि मे नारायणा अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्दा गोविन्द हरे कृष्णा गुरुवायुरप्पा नारायण नारायण नारायण